अथ सप्तदशोऽध्यायः अर्जुन उवाच शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहोरजस्तमः श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावज सात्विकी राजसी चैव तामसी चेति तां शृणु सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषः यो यश्रद्धः स एव सः यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः कर्षयन्तःशरीरस्थं भूतग्राममचेतसः माञ्चैवान्तःशरीरस्थं तान् विद्यासुरनिश्चयान् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु आयुः सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः रस्यास्निग्धा स्थिरा हृद्याः आहारा सात्विकः प्रियाः कट्वं ललवणात्युष्ण तीक्ष्णरुक्षविदाहिनः आहारा राजसस्येष्टाः दुःखशोकामयप्रदाः यातयामं गतरसं पूतिपर्युषितं च यत् उच्छिष्टमपि चामेध्यं भोजनं तामसः प्रियम् अफलाकाङ्क्षिभिर्यज्ञः विधिदृष्टो य युज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् इज्यते भरतश्रेष्ठ तञ्यज्ञं विद्धि राजसं विधिहीनमसृष्टान्नं मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवद्विजगुरुप्राज्ञ पूजनं शौचमार्जवं ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते मनः प्रसादः सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपो मानसमुच्यते श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसञ्चलमध्रुवं मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसमुदाहृतं दातव्यमिति यद्दानं दीयतेनुपकारिणे
Deshe kale cha patre cha taddanam satvikam smritam yattu pratyupakarartham phalamuddishya vapunaha diyate cha pariklishtam taddanam rajasam smritam adesha kale yaddanam apatrebhyascha diyate asatrutamavajnatam tattamasamudahritam om tatsaditi nirdeshah brahmanastrividhasmritah brahmanastena vedascha yajnascha vihitah pura tasmado mityudahritya yajnadanatapah kriyah pravartante vidhanoktah satatam brahmavadinam taditya-nabhisandhaya phalam yajnatapah-kriyah dana-kriyascha vividhah kriyante mokshakankshibhih sadbhave sadhubhave cha saditye tat prayujyate prashaste karmani tatha sachchabda partha yujyate yajne tapasi dane cha sthiti saditi chochyate karma chaiva tadarthiyam saditye vabhidhiyate ashraddhaya hutam dattam tapastaptam kritam chayate asadityuchyate partha nacha tat pretya no iha om tat sat iti shrimad bhagavad gita su upanishad su brahma vidyayam yoga shastre shri krishna arjuna samvade shraddhatraya vibhaga yogo nama saptadasho dhyayah